हरिः ओम्। अथ श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे सप्ततितमोऽध्यायः। श्रीशुक उवाच अथोष्यस्युपवृत्तायां कुक्कुटान् कूजतोषपन् गृहीतकण्ठ्यः पतिभिर्माधव्यो विरहातुराः। वयं स्यरुर्वन् कृष्णं बोधयन्तीव वन्दिनः गायत्स्वलित्स्वनिद्राणि मन्दारवनवायुभिः। मुहूर्तं तं तु वैदर्भी नामृष्यदति शोभनं परिरम्भणविश्लेषात् प्रियबाह्वन्तरं गता। ब्राह्मे मुहूर्त उत्थाय वार्युपस्पृश्य माधवः दध्यौ प्रसन्नकर्ण आत्मानं तमसः परम्। एकं स्वयं ज्योतिरनन्यमव्ययं स्वसंस्थया नित्यनिरस्तकल्मषम्। ब्रह्माख्यमस्योद्भवनाशहेतुभिः स्वशक्तिभिर्लक्षितभावनिर्वृतिम्। यथा प्लुतोऽम्बस्य मले यथा विधि क्रियाकलापं परिदाय वाससि चकार सन्ध्योपगमादिसत्तमो हुतानलो ब्रह्म जजापवाग्यतः। उपस्थायार्कमुद्यन्तं तर्पयित्वात्मनः कलाः देवान् ऋषीन् पितॄन् वृद्धान् विप्रान्नभ्यर्च्य चात्मवान्। धेनूनां रुक्मशृङ्गीणां साध्वीनां मौक्तिकस्रजां पयस्विनीनां गृष्टीनां सवत्सानां सुवाससां ददौ रूप्यखुराग्राणां क्षौमाजिनतिलैः सह अलङ्कृतेभ्यो विप्रेभ्यो बद्धं बद्धं दिने दिने। गो विप्रदेवता वृद्ध गुरून् भूतानि सर्वशः नमस्कृत्यात्मसम्भूतिर्मङ्गलानि समस्पृशत्। आत्मानं भूषयामास नरलोकविभूषणं वासोभिर्भूषणैः स्वीयैर्दिव्यस्रग् अनुलेपनैः। अवेक्ष्याज्यं तथादर्शं गोवृषद्विजदेवताः कामांश्च सर्ववर्णानां पौरान्तःपुरचारिणां प्रदाप्य प्रकृतिः कामैः प्रतोष्य प्रत्यनन्दत। संविभज्याकृतो विप्रान् स्रक्ताम्बूलानुलेपनैः सुहृदः प्रकृतिर्दारान् उपायुङ्क्त ततः स्वयं तावत् सूत उपानीय स्यन्दनं परमाद्भुतं सुग्रीवाद्यैर्हयैर्युक्तं प्रणम्यावस्थितोऽग्रतः। गृहीत्वा पाणिना पाणि सारथेस्तमथारुहत् सात्यक्युद्धवसंयुक्तः पूर्वाद्रीमिव भास्करः ईक्षितोऽन्तः पुरस्त्रीणां सव्रीड प्रेमवीक्षितैः कृच्छ्राद्विसृष्टो निरगात् जातहासो हरन्मनः। सुधर्माख्यां सभां सर्वैर्वृष्णिभिः परिवारितः प्राविशद्यन्निविष्टानां न सन्त्यङ्ग षडूर्मयः। तत्रोपविष्टः परमासने विभुर्बभौ स्वभासा ककुभो वभासयन्। वृतो नृसिंहैर्यदुभिर्यदुत्तमो यथोडुराजो दिवितारकागणैः। तत्रोपमन्त्रिणो राजन् नानाहास्यरसैर्विभुम् उपतस्थुर्नटाचार्या नर्तक्यस्ताण्डवैः पृथक्।
मृदङ्गवीणामुरज वेणुतालधरस्वनैः ननुतुर्जगुस्तुष्टुवुश्च सूतमागधवन्दिनः तत्राहुर्ब्राह्मणाः केचिदासीना ब्रह्मवादिनः पूर्वेषां पुण्ययशसां राज्ञां च कथयन् कथाः तत्रैकः पुरुषो राजन् आगतो पूर्वदर्शनः विज्ञापितो भगवते प्रतिहारैः प्रवेशितः स नमस्कृत्य कृष्णाय परेशाय कृताञ्जलिः राज्ञामावेदयद्दुःखं जरासन्धनिरोधजम् ये च दिग्विजये तस्य सन्नतिं न ययुर्नृपाः प्रसह्य रुद्धांस्तेनासन् अयुते द्वे गिरिव्रजे कृष्ण कृष्ण प्रमेयात्मिन् प्रपन्न भयभञ्जन वयं त्वां शरणं यामो भवभीताः पृथग् धियः लोको विकर्मनिरतः कुशले प्रमत्तः कर्मण्ययं त्वदुदिते भवदर्चने स्वे यस्तावदस्य बलवानिह जीविताशां सद्यश्चिनत्यनिमिषाय नमोऽस्तु तस्मै लोके भवान् जगदिनः कलयावतीर्णः सद्रक्षणाय खलनिग्रहणाय चान्यः कश्चित् त्वदीयमतियाति निदेशमीश किं वा जन स्वकृतमृच्छति तन्न विद्मः स्वप्नायितं नृपसुखं परतन्त्रमीश शश्वद्भयेन मृतकेन दुरं वहामः हित्वा तदात्मनि सुखं त्वदनीह लभ्यं क्लिश्यामहेति कृपणास्तव माययेह तन्नो भवान् प्रणतशोकहराङ्घ्रियुग्मो बद्धान् वियुङ्क्ष्व मगधाह्वय कर्मपाशात् यो भूभुजो युतमतङ्गज वीर्यमेको बिभ्रद्रुरोध भवने मृगराडिवावी यो वै त्वया द्विनवकृत्व उदात्तचक्र भग्नो मृधे खलु भवन्तमनन्तवीर्यम् जित्वानुलोकनिरतं सकृदूढदर्पो युष्मत्प्रजारुजति नोजित तद्विधेहि दूत उवाच इति मागधसंवृद्धा भवद्दर्शनकाङ्क्षिणः प्रपन्नाः पादमूलं ते दीनानां संविधीयताम् श्रीशुक उवाच राजदूते ब्रुवत्येवं देवर्षिः परमद्युतिः बिभ्रत्पिङ्गजटाभारं प्रादुरासीत् रविः तं दृष्ट्वा भगवान् कृष्णः सर्वलोकेश्वरेश्वरः ववन्द उत्थितः श्रीष्णा ससभ्यस्तानुगो मुदा सभाजयित्वा विधिवत् कृतासनपरिग्रहं बभाषे सुनृतैर्वाक्यैः श्रद्धया तर्पयन् मुनिम् अपि स्वेदद्य लोकानां त्रयाणामकुतो भयं ननु भूयान् भगवतो लोकान् पर्यटतो गुणः न हि ते विदितं किञ्चिल्लोकेष्वीश्वरकर्तृषु अथ पृच्छामहे युष्मान् पाण्डवानां चिकीर्षितम् श्रीनारद उवाच दृष्टा मया ते बहुशो दुरत्यया मया विभो विश्वसृजश्च मायिनः भूतेषु भूयंश्चरतः स्वशक्तिभिर्वह्नेरिवच्छन्न रुचो न मेद्भुतम् तवेहितं कोर्हति साधु वेदितुं स्वमाययेदं सृजतो नियच्छतः
यद्विद्यमानात्मतयावभासते तस्मै नमस्ते स्वविलक्षणात्मने। जीवस्य यः संसरतो विमोक्षणं न जानतो नर्तवाच्छरीरतः। लीलावतारै स्वयशः प्रदीपकं प्राज्वालयत्वा तमहं प्रपद्ये। अथाप्याश्रावये ब्रह्म नरलोक विडम्बनं राज्ञः प्रत्युष्वसे यस्य भक्तस्य च चिकीर्षितं। यक्षति त्वां मखेन्द्रेण राजसूयेन पाण्डवः पारमेष्ठ्यकामो नृपतेस्तद्भवान् अनुमोदताम्। तस्मिन् देवक्रतुवरे भवन्तं वै सुरादयः दिदृक्षवः समेष्यन्ति राजानश्च यशस्विनः। श्रवणात् कीर्तनात् ध्यानात् पूयन्ते वसायिनः। तव ब्रह्ममयस्येष किमुतेक्षाभिमर्शिनः। यस्यामलं दिवि यशः प्रथितं रसायां भूमौ च ते भुवनमङ्गलदिग्वितानं। मन्दाकिनीति दिवि भोगवतीति चादो गंगेति चेह चरणाम्बुपुनाति विश्वम्। श्रीशुक उवाच तत्र तेष्वात्मपक्षेष्वगृह्णत्सु विजिगीषया वाचः पेशैः स्मयन् भृत्य मुद्धवं प्राह केशवः। श्रीभगवानुवाच त्वं हीनः परमं चक्षु सुहृन्मन्त्रार्थतत्त्ववेत् तथात्र ब्रूह्यनुष्ठेयं श्रद्धद्मः करवाम तत्। इत्युपा मन्त्रितो भर्त्रा सर्वज्ञेनापि मुग्धवत् निदेशं शिरसाधाय उद्धवः प्रत्यभाषत। हरिः ओम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे भगवद्ध्यानविचारे 70तमोऽध्यायः। श्रीकृष्णार्पणमस्तु।